कल्याण विश्वद कल्याण वेंकटेश कल्याण विश्वद कल्याण
नमो वेङ्कटेशाय కళ్యాణోత్సవంలో పాల్గొన్న భక్తులందరూ కూడా సంకల్పం చెప్పుకోవాల్సింది. నేను చెప్పిన విధంగా అందరూ తిరిగి చెప్పవలను. శ్రీ గురుభ్యో నమః. శ్రియః కాంతాయ కళ్యాణ నిదగే నిదగేర్తినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతయే. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య శ్రీ మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భరతవర్షే భరతఖండే శతాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాస స్వామినః దివ్య సన్నిధౌ అస్మిన్ దేశే వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ శ్రీనివాస స్వామినః
ప్రీత్యర్థం మమ గోత్రోద్భవస్య. భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య, ఇప్పుడు మీ పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య, ఇప్పుడు మీ భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం, ఇప్పుడు మీ కుటుంబ సభ్యుల పేర్లు, కోరికలను, ప్రార్థనలు స్వామివారికి విన్నవించుకోవాలి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం ఇష్ట కామ్యార్థ సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః కరుణాకటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే. సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. వికనసే నమః. శ్రీలక్ష్మీవల్లభారంభాం వికనో మునిమధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. భగవతో బలేన భగవతో వీర్యేణ భగవతస్తే సా భగవతకర్మణ భగవతానుగృహీతో భగవతానుధ్యాతో భగవన్ ధ్యాత్వా భగవత్కర్మ కరిష్యామి తద్భగవానున్నితాం ప్రాణానాగమ్యాం. अस्यां श्वगतो श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थम् असदेव देवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमद्गलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासनः श्रीभूमिनीला समेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्रीवैकाठभगवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाण वैवाहिक महोत्सवकर्माङ्गं सद्योङ्कर्माङ्गं रक्षामकर्माङ्गं औपासनाग्नौ आगारकर्माङ्गं माङ्गल्यादकर्माङ्गं प्रधानहोमकर्माङ्गं वादहोमकर्माङ्गं सर्वोपकरणसद्यर्थं मृद्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये. आदौ विश्वक्सेनाराधनं करिष्ये. अदङ्गं करकाराधनं करिष्ये. ओं धाराप्तसमानशेषो सरत्सरित्सपरिपूरितेषु अपोभगनन् प्रतिपादयिष्ये. गृणोमि दत्ताकं सदकं शर्मा हितमापस्यवा श्रुतमा शान्ता शान्तमा शुभा श्रुतमा पूता पूतमा पुण्या पुण्यतमा मेद्या मेदितमा अमृता अमृतरसाः पूता पवित्रेण पूता सूर्यस्य रश्मिः. ओं येते शतंवरुणये सहस्रं विघ्निकाप्पा शावता पुरुत्रा तेभ्यो निदशतुष्टर्विश्वे देवा अमञ्चतमृतस्य करके पाञ्चभौतिकमवाहयामि जले वरुणमवाहयामि पचेत्समवाहयामि रक्तामृतमवाहयामि कलस्त्रिमवाहयामि वरुणाग्रमः इदमासनम् वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि यातवणीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि
वरुणाकर्मः गडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेनं च दुर्बाहं शङ्खचक्रसमन्वितं जगापतिं शृङ्गकेतं स्वपुष्परदवाहनं त्वमाग्नेयोगस्मादजामहे त्वा विश्वे सदात्तं महितो न शम्भो विराजन्ते सुगुणदत्तां रैषामदेशोपदानामनादिः यामे शस्तां दरितां दधातो पद्माकारमण्डले वंशक्सेनमवाहयामि शान्तमवाहयामि हरमवाहयामि अमितमवाहयामि नित्यानभैणमवाहयामि तत्पत्नीं सूत्रवतीमवाहयामि वामे जगामवाहयामि विश्वक्सेनाकर्मः इदमासनं विश्वक्सेनाकर्मः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाकर्मः पुण्यपुष्पैः पूजयामि विश्वक्सेनाकर्मः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सपन्याहं वाचयिष्ये वाच्यतां सुपन्याहं करोमि कुरुष्म सुप्रोक्षतम् अस्तो प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः शाम्यन्तघोरान् शाम्यन्तवापान् शाम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तघोरान् शाम्यन्तवापान् शाम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तघोरान् शाम्यन्तवापान् शाम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनागतो विष्णुर्विचक्रमे प्रजज्ञा सप्तदाभिः इदं विष्णुर्विचक्रमे त्रेधानि तदे पदं समोढमस्य वाघुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारकन्ने विष्णोः कर्माणि पश्यतगतो वदानि वस्पसे इन्दस्य गज्जस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरगः दिवि वचक्षुरादतं तद्विप्रासो विपण्यवो जाग्रवाकं वस्सविन्दते विष्णोर्गत्परमं पदं भद्रं कन्नेभिः शृणुगामदेवा भद्रं पश्येमाक्षविजत्राः स्तरैरङ्गैः सष्टवाकं दस्तनोभिर्वशेम देवगितं गदागुः पदमण्डसरतो अन्तिदेवागत्तानश्चक्रजलसं तनूना पुत्रा सौगत्रवतो भवन्ति मानो मद्या प्रेरिता खुर्गन्तो अदित्वन्तरिक्षमविधर्माता सविता सपुत्रः विश्वे देवादिपञ्चजना मदजलृतं यत्पुण्यं नक्षत्रं तद्गुर्वीतवभिषं यदा वै सूर्यमुदेति अथ नक्षत्रं नयति यावत् सूर्यो गच्छेत् यत्र गण्यं पश्येत् तावत् गुरुवेदकारी स्यात् पुण्याः एव कुरुते प्राणानागम्याम् अस्यां शुभतो श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्यां भवन्तो अब्रवन्तो पुण्याहं कर्मणोऽस्तो पुण्याहं भवन्तो अब्रवन्तो पुण्याहं कर्मणोऽस्तो पुण्याहं भवन्तो अब्रवन्तो पुण्याहं कर्मणोऽस्तो स्वस्ति न इन्द्रो वृद्रस्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमि स्वस्ति न परस्परददातो प्रणनागम्या अस्यां शुभतो श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्यामस्ते भवन्तो अब्रवन्तो कर्मणे स्वस्ति पुण्यामस्ते भवन्तो अब्रवन्तो कर्मणे स्वस्ति पुण्यामस्ते भवन्तो भ्रुवन्तो कर्मणे स्वस्ति रथ्यास्महव्ये नमसो मसज्ञा मित्रन्देव मतधेगन्नो अस्तु अनुराधा नविषा वर्तगन्तः तदञ्जीवं सर्वदस्सवीराः प्राणानागम्या अस्यां शुभतो श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्याहं वृद्धिं भवन्तो भ्रुवन्तो कर्मर्जितां पुण्याहं वृद्धिं भवन्तो भ्रुवन्तो कर्मर्जितां पुण्याहं वृद्धिं भवन्तो भ्रुवन्तो कर्मर्जितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपो विष्टामयापवस्थानभोज्ये साधन आपो जनगताजनः पवमानस्वर्जनः पवित्रनिदर्शनिः यः पोदासपुनातमां पणन्तमादेव जनाः पणन्तवनबोधिगां पणन्त विश्व आगमः चतवेद पवित्रपदे पवित्रेण पुनाहिमां शुक्रेण देवतीत्यदे आग्ने कृत्वा कृतो कुम्भृणो यत्ते विवित्तपक्षिषे आग्नेवतमन्तरा ब्रह्मतेन पुनीमहे उपाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुणति देव्याघात् यस्यै भक्वैस्तनवा वेतवष्टाः तगावतमाद्येषो वयज्ञस्यापदगौरगीना वैश्वणरो सविर्मा पुणातो वातप्राणेने शिरोमगोभोः द्यावा पृथिवीपयसापयोभिः वृतावरी यज्ञगे मा पुनीतां पुरद्वस्य विदस्त्रिभिः वरजुष्टैर्देवन्नभिः आग्ने दक्षयै पुनाहिमां येन देवा अपुनता येनापो दिव्यङ्गदः तेन दिव्येण ब्रह्मणा इदं ब्रह्म पुनीमहे यः पाववाणी नृत्येति विसम्प्रकम्बसं सर्वकं सबोधमश्नाति सविदं मातरिष्मणा अवमानीर्यो वद्येति विसम्प्रकम्बसं तस्मै सरस्वती दुहे क्षेरकं सर्पिर्मधोदकम् अवमानी स्वस्यगणी हृदगाही पयस्वती विसम्मृतोर्सः ब्राह्मणे शमुदकमिदं पवमानीर्दिशन्तनः इवं लोकमदो अमं कामान् समर्थयन्तनः देवे देवैः समावृताः पवमानी स्वस्यगणी हृदगाही कृतस्तनः विसम्मृतोर्सः ब्राह्मणे शमुदकमिदं येन देवा
पवित्रेण आत्मानं पुनते सदा किरणधरस्वधारेण मान्यपुणन्तु मां प्राजापत्यं पवित्रं ततोऽद्यामुखं हिरण्मयं तेन ब्रह्मविदोभयं भूतं ब्रह्म पुनीमहे इन्द्रस्तु नीति सगमा पुनातो सोमस्वस्यावृणः समीक्ष्य यमो राजा प्रवणाभिप्रातमां ततवेदामोज्जगन्त्या पुनातो तच्छम्योरावृणीमहे गातुं विज्ञागा गातुं विघ्नपतगे दैवी स्वस्तिरस्त्रः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेषजं षण्णो अस्तुद्विपदे कञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां दिवार्कुशो मार्जगन्तां दक्षिणागां दिशिभाषा पितरो मार्जगन्तां प्रतीच्यां दिशिगृहा पशवो मार्जगन्तामुदीच्यां तिस्यापोषतयो वनस्पतयो मार्जगन्तामूर्ध्वागां यज्ञः संवत्सरो यज्ञपतिर्मार्जगन्ताम् अथो धराधरेर्नागेभ्यो मार्जगन्ताम् अणोरणीयान् महतो महीयानात्मा गुहायां निहितो सजन्तोः तमक्रतं पश्यति वीतशोको धातुप्रसादात् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्ताच्युतः समितः सप्तजिह्वा सप्तगिमे लोकायेषु चरन्ति प्राणा गुहासखां निहिताः सप्त सप्त अतः समुद्रागृहश्च सर्वेऽस्मान् चिन्तन्ते चिन्तवः सर्वरूपाः अतश्च विश्वावोषधगौरसाश्च येनैष भूतस्तुष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीकवीनां शर्विप्राणां मगिषो मृगाणां सेनाकृध्रानागस्वैधर्वनानागं स्वपवित्रमर्त्यैतिरेभन्ने पुरुणाकर्मः विष्टक्सेनाकर्मः पुनःपाद्यं पुनरर्घ्यं पुनराचरणीयं समर्पयामि यदा सुखं यथास्थनं प्रतिष्ठापयामि सुमनार्थं क्षेमाय पुनरागमनाय च वैवाहिकमहोत्सवकर्माङ्गं रक्षाबन्धनपूजां च करिष्ये ओम षण्णो दत्तां निपदोधिकर्तां स्वयंवरग्रे मृतगे मृतागाम् ओम षडमवाहयामि सहस्रशमवाहयामि अनन्तमवाहयामि
नगरजमवाहयामि शेषाग्रमहागिरमासनं शेषाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि याजमनीयं समर्पयामि शेषाग्रमः पुण्यपुष्पैः पूजयामि शेषाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओम स्वस्ति नो आमेतामस्विना भगस्वस्ति देवेतर नर्मणः स्वस्ति पूषा असुरोधसातनः स्वस्ति ज्ञावा पृथिवी सुचेतना स्वस्तके वयवब्रवामहे समं वस्ति भुवनस्य गस्पतिः बृहस्पतिं सर्वगणं वस्तके स्तग आदित्यासो भवन्तनः विश्वे देवानो अद्यानुस्तके वैश्वानरो वसुरग्निस्वस्तके देवा अवन्त्रभुवस्वस्तके स्तनो रुद्रपात्वं हासः स्वस्तिमित्रा वरुणा स्वस्तिपद्ये रेवती स्वस्ति नगीन्द्रश्चाग्निशस्त्रोदिते कृते स्वस्ति बन्धा मनुसरेम सूर्यचन्द्रमसा विवा पुनर्दताग्नता जानता सङ्गमे महे स्वस्तगनं तार्क्षमंष्णै महद्भूतं वागसं देवतानाम् असुरग्नमिन्दसकं समत्सो बृहद्यसोणावमिवारुहेम अं होमुच माङ्गीरसङ्गयञ्च स्वस्न्यात्रयं मनसा जतार्क्षम् प्रयतमानुशरणं प्रपद्ये श्रुतसम्भादे शमगन्नो अस्तु शुभगं शुभम् वृषेन्द्रपुरगेतुनश्वस्तिना अभयङ्करः विष्णवे नमः रक्षाबन्धनं करोमि
मेदिनी देवी वसुन्धरा स्यात् सुधा देवी भासवी ब्रह्मवट्टसपुत्रनागं श्रोत्रं विष्णुर्मणः भूदेव्यै नमः रक्षाबन्धनं करोमि विष्णुस्मां रक्षतु चक्रमूर्तं धनः पूर्वकं सक्तर्दक्षिणम् अपरं गदोदीचेन्नन्दकोदस्तात् वासुके रन्तरेषुतरे स्त्राः विज्ञाधीशात्प्रसादादिन्द्रभगात् दुःखाद्यमो वरुणो विक्रमात् कुबेरार्दक्षगात् श्रेः सर्वाभ्यभूनाभ्य सम्यक्षुमनसः सर्वे रक्षन्तु रक्षाबन्धनधारणमुहूर्तः सुमुहूर्तोऽस्तु प्राणानागम्य अस्यां श्रुतौ श्रीनदस्वनः वैवाहिकमहोत्सवकर्माङ्गमोपासनाग्नौ आघारं करिष्ये ॐ ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुग्धैर्वा वृद्धां संशुद्ध आसीर्वा नमत्तो इन्द्रशुद्धो नागहि शुद्धशुद्धाभिरूतिभिः शुद्धोरगिन्निधा आरिगा शुद्धो मध्यः सौम्यः मयि देवा दृढमागजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्याहोतारावृन्दपूर्वेरिष्टास्यामधनुवा सुवीराः उद्दन्यमानमस्य अमेत्यं पाप्मानमजमानः सगन्तो शिवानशन्तु प्रदश्च स्रशन्नो माता पृथिवी तोकसाता तत्सवितुर्वरेण्यम्बर्गो देवस्य धीमहि धियो यो न प्रचोदयात् गतप्रदेको गतयो निरग्नेर्गतैः समिद्धो गतमस्यान्नं गतपृढस्त्वा सरितोपहन्ते कथं पिबन्सि गजायक्षिदेवान् अविधिरमुण्यस्व उणिधिरमुण्यस्व स्वस्तिरमुण्यस्व देवसवितः प्रसुवा तत्सवितुर्वरेण्यम्बर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विधिमतस्सुरुचो वेन आवह स भूत्न्यापमा अस्य वेष्टाचितश्च नदश्च वः ॐ ब्रह्माणमवाहयामि प्रजातमवाहयामि हिरण्यकल्पमवाहयामि पितामहमवाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनुकं सोमो अर्वन्तमासकं सोमो वीरं कर्मण्यं ददातु साधन्यं विदत्तकं सभेगं प्रदस्रणं योदास तस्मै ॐ सोमवाहयामि यज्ञाङ्गमवाहयामि इन्द्रमवाहयामि चन्द्रमवाहयामि सोमाय नमः इदमासनं ब्रह्मसोमादिभ्यो नमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमादिभ्यो नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुप्रीतः सुप्रसन्ना वरदा भवतु ब्रह्मन् प्रोक्षयिष्यामि समप्रोक्षयिष्यामि प्रोक्षयज्ञं देवतावर्धयत्तन्नाकस्तपुष्टेजमानो वस्तु सप्तऋषीणागं सुकृताम्यत्लोकस्तत्रैवं विज्ञजमानं च देहि ॐ प्रोक्ष पात्रादातावमादाग पवित्रे एस्तो वैष्णव्येस्तो यज्ञे एस्तो वागपूतेस्तो विष्णोर्मनसा पूतेस्तो यज्ञस्य पावनेस्तः दिवे त्वा अन्तरिक्षागत्वा पृथिव्यै त्वा कोषागत्वा आदित्यव्यञ्जनमसि पूर्णां प्रसन्तास्तुनामि पाठस्थं देवेभ्यः विष्णवे नमः विष्णोस्तूपोऽसि इति प्राच्य दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो विष्णोस्तूपोऽसि पश्चिमतो विष्णोस्तूपोऽसि विष्णुमवाहयामि महाविष्णुमवाहयामि सदा विष्णुमवाहयामि व्यापिनाडमवाहयामि श्रुतासि घृतासि ध्रुवासि तारुणासि वनस्पत्यो देवेभ्यः छन्दस्व पृथिव्यापो गृहीष्यामि ब्रह्मन्नपप्रणेष्यामि यजमानवाचं यच्च सोमापप्रणेष्यामि यजमानवाचं यच्च प्रणययज्ञं देवतावर्धयत्तन्नाकस्तपुष्टेजमानो वस्तु सप्तऋषीणाकं सुकृतान्मित्रलोकस्तत्रैवं विज्ञजमानं च देहि ॐ प्रणग को व कोवो जनक्तो सवो जनक्तो संविशन्तां दृढपात्राणि देवगज्यागी दक्षिणप्रणदो ब्राह्मण तीर्थेन प्रजातिमवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि अग्निमवाहयामि सोममवाहयामि अग्निशोमानवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि वसुनवाहयामि मृतमवाहयामि रुद्राणवाहयामि आवौपस्पृश्य श्रीविष्णुमवाहयामि बृहस्पतिमवाहयामि मित्रमवाहयामि मृणमवाहयामि आदित्यानवाहयामि अश्विनामवाहयामि पूषणमवाहयामि कक्षमवाहयामि सोममवाहयामि औपासनज्ञविस्वान् देवान् सर्वदेवानवाहयामि आज्यपात्रे ब्रह्मेष् नरपामि इन्द्राष् नरपामि मधुभ्योष् नरपामि वर्भ्योष् नरपामि
रुद्रेभ्यो नृपामे आपा उपस्पृश्य श्रीविष्णवे नृपामे बृहस्पतिभ्यो नृपामे मित्रादिभ्यो नृपामे वरुणादिभ्यो नृपामे आदित्येभ्यो नृपामे अस्भ्यां नृपामे पूष्णेभ्यो नृपामे कक्षादिभ्यो नृपामे कक्षे सोमादिभ्यो नृपामे औपासनज्ञाभ्यो नृपामे विश्वेभ्यो देवेभ्यो नृपामे सर्वदेवेभ्यो नृपामे आज्यं तत्पदिश्रयामि चरं तत्पदिश्रयामि अग्ने ज्योतिरसे समितः स्वाहा अमृतमसि वा ऋणमसि अन्ततकं रक्षो अन्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातयः चित्पदस्थापना तच्चिद्दनेन वसो सूर्यस्य रस्तवे स्वाहा वाक्पदस्थापना तच्चिद्दन भवित्रेण वसो सूर्यस्य रस्तवे स्वाहा देवस्थासवितापना तच्चिद्दन भवित्रेण वसो सूर्यस्य रस्तवे स्वाहा करसम्पूर्णा वा सविता गृहीत्वा मूलाग्राभ्याङ्गतग्स्पर्शयित्वा अभ्यच्छ अक्षता आद्य सुरभिः इमामे नैष्टका देवस्सन्तो इन्द्राग्रमः अग्नये नमः यमाग्रमः ऋतये नमः वरुणाग्रमः वायुवे नमः कुबेराग्रमः ईशानाग्रमः अग्नये नमः उतमहाग्रमः कुथाश्री नमः कृष्णर्त्रे नमः व्योमाय नमः वैश्वानराय नमः यज्ञपुरुषाग्रमः अविधर्मण्यस्व मृतिर्मण्यस्व गौस्तिर्मण्यस्व देवसवितप्रथमा अगन्तगत्म आत्मजतवेदस्तेनेत्य सवर्धस्व चेत्नवर्तगचास्मानपतिगा भसुमुत्सेनान्नाद्येन समेतय स्वाहा वायुव्यादाग्नेगान्तं प्रजापतये स्वाहा दैत्याधीशानान्तमिन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा आपा उपस्पृश्य श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा शुभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा अक्षये सोमाय स्वाहा उपासनेज्ञाय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा कर्व्याभिगार्या चरुं सावित्र्या गृहीत्वा जुक्त्वा व्यागते ज्योति ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं बुद्ध्वस्वाहा अवितेरमक्कस्ताम् अवितेरमक्कस्ताम् स्वस्तिरमक्कस्ताम् देवसवितप्रासावीः प्राणानागम्याम् अस्यां शवतौ श्रीनिवासस्वमनः वैवाहिकमहोत्सवकर्माङ्गमोपासनाग्नौ आघारान्ते स्वरमन्ततन्त्र सवदोषप्रायश्चित्तार्थम् अतो देवदेवेष्णावतिर्घोष्ये उदरमुन्यस्व स्वस्तिरमुन्यस्व देवसवितप्रसुवाम् अतो देवा अवन्तनागतो विष्णुभुजक्रमे पृथिव्या सप्तदा स्वाहा पिदं विष्णुभुजक्रमे त्रयधानदते पदं समोढवस्य भागं सुरे स्वाहा त्रीणि पदावचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणधारगन् स्वाहा विष्णो कर्माणि पश्यजगतो अवतारस्पदे इन्द्रस्य गज्जस्सका स्वाहा तद्विष्णो परमं पथकं सदा पश्यन्ति सूर्यः देवचक्षुरागतग् स्वाहा अद्यप्रासो पण्यवो जाग्रवाकं वसविन्दते विष्णोर्गत्परमं पदग् स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अवितरमग्गस्ता अनतरमग्गस्ता स्वस्तिरमग्गस्ता देवसवितप्रासावीः చూచి చూచి నీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి నీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా
చూచి చూచి నీ పెండికి సోవాన పాడేముగాక నీ చేతలిట్టివని మేమించగలమా ఆ, ఆ. महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्याप्रणदत्याभ्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानामेकतमे पृथव्यप्ते च वायुराकाशवदहङ्कारं व्यक्ताव्यक्तसप्तावरणेनावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराह कूर्मानन्ताष्टदिग्गजो परिप्रतिष्ठितानाम् आतल वितल सुतल तलातल रसातल महातल पाताళाख्य सप्तलोकानामूर्धभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षण्लोकानाम् अधोभागे महानालागमानस्य पणिराजस्य जडस्य सहस्रपणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जर पुष्पदन्त सार्वभौम सुप्रतीकाख्याष्टदिग्दन्ते शुण्डात्तण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजते इंद्राग्नेयमनिरति वर्णवायुकुबेरगीशानाख्य अष्टलोकपालकपरिपालिते लोका लोकाचलवलगिते लवनेक्षुसुरासप्रतिदिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुशक्रोजकसाल्मली पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयसदृक्षवत्पिण्डपादयात्राख्य सप्तकुलपर्वत विराजिते भारत किं पुरुषहरीरावतभद्राश्वकेतुमाल हिरण्यकरणकगुरुवर्षाख्यणवर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकबस्ति पुन्नागन्धर्वसौम्यवर्णभरताख्य नवकण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50 विस्तीर्ण भूमण्डले लक्षगोचर विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवंती कुरुक्षेत्रादि संभूमध्यरेखाया पुरदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले सकल देवता सन्निधौ अनेकजन्मसु इकजन्मणि च एतक्षणपर्यन्तं बाल्ययौवन कौमारवार्धकेषु प्रकाशे च आवर्त अनावृत महापातकादि समस्तक्षगार्धं दशपूर्वेषां दशापरेषां मद्वं स्यानां मातृवं स्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामातपसङ्गात कालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरलोके निवासित्यर्थं द्विगुणीकृत अग्निष्टोमतिरात्राप्तोर्याम शान्तप्रवाजपेय पुण्डरीक अश्वमेधकृतो पुण्यपरावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति श्रीतमोक्षवलसिद्ध्यर्थं श्रीविकणो मुनीन्द्रमतानुसारिभिः भृग्वादन्मन्वदुष्टादिभिः दिव्यमहर्षिभिरुक्त गृह्यधर्मशास्त्र पुराण इतिहास प्रतिपाद कन्यादानकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शन पाञ्चजन्यकौमोदकीनन्दकशार्ङ्गादि दिव्यपञ्चायतरस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकांसकवच्छास्त्रोक्तमार्गेण आङ्गे स भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य पंचव्यूहवेदेन प्रवर्तमानस्य पारतत्त्वविभवव्यूह अन्तर्गामी अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोक्यातिवशात् उत्पत्तिस्थले कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राग आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वित भारद्वासगोत्रोद्भवस्य समस्तदेवता निकुट मकुटमनिगणविजृम्भित पादारविन्दस्य अर्चावतार प्रद्युम्नावतारस्य
श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राग आङ्गे स भारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्वितः भारद्वासगोत्रोद्भवाग भक्तलोकपरिपालनाग किरीटहारकेयूर दिव्याभरणभूषिताग श्रीवत्साङ्कितवक्षस्काग दिव्यकौस्तुभालङ्कृताग दिव्यपीताम्बरधराग दिव्यमाल्याशोभिताग प्रपन्नपारिजाताग निजावताराग स्वर्णगरुडवाहनारूढाग अचिन्त्यात्मतनित्ययवरस्वभावलावण्य तेजोरत्नाकराग सकलशाखाध्यागिनो अखिललोकपवित्रगोत्राग स्वर्णनक्षत्रे मकररासौ जाताग श्री श्रीनिवासस्वामी परब्रह्मणे वराग भार्गवच्यवन आप्नुवान औरवेदल पंचानुषय प्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं प्रातुनां सुरांगना संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्त्रनिवासिनीं आनन्दगुणात्मकां मूलप्रकृतिरूपाम् उत्तरगुणनक्षत्रे कन्यारासौ जातां प्रगोः सङ्कल्पधनकां श्रीदेवी नाम्नीमां कन्यां वृणीमहे दास्यामि काश्यपावत्सारणे द्रुत्तगानुषय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालंकारवतीं सकलसुरांगना संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीं अत्यन्तसौन्दर्यवतीं बहुश्यामलाङ्गी रेवती नक्षत्रे मीनरासौ जातां कश्यपप्रजापतेः सङ्कल्पधनकां भूदेवी नाम्नीमां कन्यां प्रणीमहे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यां विष्णवेतुभ्यं ब्रह्मलोकजगेशगा कन्यां स्वलङ्कृतां सात्वीं श्रीलागसमेधसे प्रयतोऽहं प्रगच्छामि जन्मकामार्थिसिद्धगे विश्वम्भरा सर्वभूता साक्षिणः सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणाति कमलापतिः कन्यादानमुहूर्तस्य मुहूर्तोऽस्तु
प्रजापतिस्वाभगं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अदः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। प्रजापतिस्वामगं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अदः सीता सावित्री भूदेव्यै नमः माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तस्य मुहूर्तोऽस्तु। గోవింద గోవింద హరి గోవింద దేవుడొక్కడే మాకు దిక్కుగాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కదలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కదలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని గోవింద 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 పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి తెచ్చిన మీదటి శుద్ధులు ఏటివో కాని పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి తెచ్చిన మీదటి శుద్ధులు ఏటివో కాని రచలబడే మా గుట్టు రమణుల చేతబెట్టు గోవింద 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 రచలబడే మా గుట్టు రమణుల చేతబెట్టు అచ్చమై ఇందుకు పరిహరమేదు కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కదలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని
గాలి ముట చిక్కితిమి కన్న చోటే తొక్కితిమి ఆలించి ఏమిటి వారమయ్యేమో కాని ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నేరణుమన్యతాం ఇయన్నార్యుపభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాం జ్ఞాతయో మమ స్మహా ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నేరణుమన్యతాం ఇయన్నార్యుపభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాం జ్ఞాతయో మమ స్మహా ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవదనాత్ తదగ్నేరణుమన్యతాం ఇయన్నార్యుపభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాం జ్ఞాతయో మమ స్వాహా ఓం భూస్మః ఓం భువస్మః ఓం శివస్మః ఓం భూర్భువస్వస్మః అవితరమగ్రస్తా అవితరమగ్రస్తా సస్తరమగ్రస్తా దేవసవితప్రాసావీః ప్రాణానాగమ్యాస్యాం శుభతో శ్రీనివాసస్వరః వైవాహికమహోత్సవర్మాంగమోపాసనాగ్నో హోమాంతే సౌదోష ప్రాగశ్చిత్తార్థం మతో దేవాదివైష్ణవతిర్హోష్కే ఉదరమన్యస్మ స్వస్తిరమన్యస్మ దేవసవితప్రసుమ ఓం అతో దేవా అవంతనాగతో విష్ణుర్విచక్రమే పృథివ్యాసృతనా విస్వాహ గదం విష్ణుర్విచక్రమే త్రేధానుదే పదం సమోఢమస్యమాగం సురే స్వాహ త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యః ధర్మాన్ని ధారయన్ స్వాహ విష్ణు కర్మాణి పశ్యతగతో మతానిపతే ఇంద్రస్య గజ్జస్సగా స్వాహ తద్విష్ణు పరమం పదకం సదా పశ్యంతి సూర్యః దివి వజక్షురాయుతగ్గ స్వాహ అద్యప్రాసో పణ్యవో జాగ్రవాగం వస్విందతే విష్ణోర్యత్పరమం పదగ్గ స్వాహ ఓం భూస్వాహ ఓం భువస్వాహ ఓం శివస్వాహ ఓం భూర్భువస్వాహ అవితరమగ్రస్తా హస్తరమగ్రస్తా దేవసవితప్రాసావీః ప్రాణానాగమ్యాస్యాం శుభతో శ్రీనివాసస్వరః వైవాహికమహోత్సవర్మాంగమోపాసనాగ్నో తమసాజ్ఞాతవృష్టాంతో హోమం గరిష్యే అవితరమన్యస్వ స్వస్తిరమన్యస్వ దేవసవితప్రసువా ఓం దేశగణోత్రిజాన్మహాకరం అగ్నగే స్వాహ అగ్నగే ఎన్నాథాగ స్వాహ అగ్నగేన్నపతగే స్వాహ ప్రజాపతగే స్వాహ ఇంద్రాగ స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ సర్వాభ్యో దేవతాభ్య స్వాహ సర్వత్రైవాదిష్టం సర్వత్రైవానాదిష్టం తదముష్మై స్వాహ అగ్నగే సుష్టకృతే స్వాహ వాస్తుపతే నమో వాస్తుపతగే స్వాహ యన్మ ఆత్మనో మిందాపూతనిస్తత్మనః జతవేద విచర్షణి స్వాహ పునర్నిచక్షురాత్ పునరేంద్రో బృహస్పతిః పునర్వే అసురాం చక్షురాత్తమక్షో స్వాహ ఇష్టేభ్య స్వాహ పునర్నష్టేభ్య స్వాహ వేదం దృష్ట్యై స్వాహ నిష్కృత్యై స్వాహ దౌరాద్యై స్వాహ దైవీభ్య స్వాహ తనోభ్య స్వాహ హృద్యై స్వాహ సమృత్యై స్వాహ సర్వసమృత్యై స్వాహ ఓం ఏదో ఓషితిషీమహి స్వాహ धूमैदेहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा अग्निर्भुक्तग् स्वाहा वेदिर्भुक्तग् स्वाहा द्योर्भुक्तग् स्वाहा पृथिवीभुक्तग् स्वाहा अग्निर्जीर्णग् स्वाहा वेदिर्जीर्णग् स्वाहा द्योर्जीर्णग् स्वाहा पृथिवीजीर्णग् स्वाहा ओम सप्तते अग्ने समितः सप्तजिह्वा सप्तऋषगः सप्तधाम प्रियाणि सप्तहोत्रा आसदसात्वा गसन्ते सप्तगो नीरा प्रणस्व गतेन स्वाहा सुदान विद्वान् नष्टभृतेन पूर्णमागतिञ्जुहोमि मनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्रागजहोमि स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो द्यौस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्तृप्यन्ताम् अवितरमग्रस्ता हस्तरमग्रस्ता देवसवितप्रासावी दक्षिण उत्तरतो आवाहितान् देवताभ्यो नमः यदा सुखं यथा स्तमदुष्टापयां सुपरार्थं क्षेमाय पुनरागमनागच्छ पूर्णं मे भूया सर्वं मे भूया अक्षतमक्षित्ये जुहोमि
राज्यां दक्षिणायां प्रतीच्यां प्रतीच्यां पूर्वायां अधनायां माप्यगन्तां पश्चिमदः परिजोपनगां दक्षिणदः परिजोपनगां उत्तरदः परिजोपनगां पश्चिमतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि सर्वान् प्रसमोक्ष्य गन्धिं विसृज्य अद्भिप्रोक्ष्य आप्यागन्ताम् इति जुहोति आप्यागन्तामापपोषति गोमर्तां प्रसतगच्छतिवं गच्छतो नो वृष्टिमेरगस्माः सुद्यन्तां देवसदनकं सुद्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रगाकुशं जमदग्ने कश्यपस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तत्रगाकुशं दीर्घायुष्मागा फलागा सतागा सतं च वर्चसे त्रगाकुशम् भूतिस्माते लवते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतगौर्भूतिः आदित्यः सोमो नमः त्रगाकुशं जमदग्ने कश्यपस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं दीर्घागत्वागा फलागा दतागा तदञ्जवर्तसे त्रगाकुशम् आपोह कृष्णामगापुवस्तानभूद्धेधातना महेरणाय दक्षसे योवस्वतमो विस्तस्य पाचकते घनः कृतिरिव मातरः तस्मा अरङ्गमावभोग्यस्य क्षगागहिन्वता आपो जनगताजनः यत्ते अग्ने तेजस्ते नाहं तेजस्वी भूया संयत्ते अग्ने वर्चस्ते नाहं वर्चस्वी भूया संयत्ते अग्ने हरस्ते नाहं हरस्वी भूया मगे प्रजां मगेन्द्रेन्द्रियं ददातु मगे मेधां मगे प्रजां मगे सूर्यो ब्राधो ददातु मंत्रहीनं क्रियाहीनं भक्तिहीनं हुतासनां यत्कृतमयादिपरिपूर्णं तदस्ते प्रायश्चित्तनेशानि होमकर्मात्मकानि वै यानि तेषामशेषेण कृष्णानुस्मरणं परं नागेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वावात् कौरोमि यद्यत् सकलं परस्मै नारायणागे समर्पयामि सर्वं श्री श्रीनिवासार्पणमस्तु ब्रह्मणे नमः सोमाय नमः सर्वोपचारान् समर्पयामि यथासकं यथास्तप्रतिष्ठापयामि समरात्मं क्षेमाय पुनरागमनाय च अग्नये नमः गुडोपहारं समर्पयामि अग्नये नमः आज्योपहारं समर्पयामि अग्नये नमः आदित्योपगच्छ तत्सब्रह्मार्पणमस्तु सर्वं श्री श्री भूमिनीला समेत श्री श्रीनिवासार्पणमस्तु।